ॐ श्रीगणेशाय नमः। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलादरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते पदैत्यकम् नताशुभासुनाशकं नमामि तं विनायकम् नतीरातिभीकरं नवोदितार्कभास्वरम् नमत्सुरारिनिर्झरं नतादिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम् महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरे भवक्तमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तसं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरं गणेशरम् अरोगतं मदोषतं सुसाहितिं सुपुत्रतां समाहितायुरष्ट्रभूतिमभ्युपैति सोचिरात् इति श्री शङ्कराचार्यविरचितं गणेशपञ्चरत्नं सम्पूर्णम्।